प्रिय प्रेक्षकाः नमस्ते। अत्र त्रिग्रहयोगे वयं सूर्य कुज रविजानां त्रिग्रहयोगः एव अत्र चर्चां कुर्मः। अत्र त्रिग्रहयोगे कर्तारः के भवन्ति? आदित्यः भवति, आदित्यपुत्रः शनिः भवति, कुजश्च भवति। तेषां त्रिग्रहयोगः कीदृशरूपेण योगकर्तुः विषये समीचीनरीत्या असमीचीनरीत्या वा प्रवर्तते इत्येव चिन्ताम् अत्र वयं कुर्मः। विकलाङ्गो धनरहितो नित्यं रोगान्वितो मनुजः स्वजनरहितोऽतिमूर्खः क्षितिजार्कजभानुभिः सहितैः। क्षितिज अर्कजभानुभिः सहितैः। क्षितिजः इत्यस्य कुजः इत्यर्थः, अर्कजः इत्यस्य अर्कपुत्रः शनिः भवति, पुनः भानुः सूर्यः। येभिः सहितैः नरः कीदृशः भवति? सः विकलाङ्गः भवति, सः अङ्गवैकल्ययुक्तः भवति। विकलम् अङ्गं यस्य सः विकलाङ्गः। सः धनरहितः भवति, सः धनिकः न भवति, सः अकिञ्चनः भवति। धनेन रहितः धनरहितः। धनरहितो नित्यं सः सदा धनरहितः भवति, सः सदा अकिञ्चनः भवति इत्यर्थः। सः रोगान्वितः मनुजः भवति, सः नित्यरोगी भवति। रोगेण अन्वितः रोगान्वितः, सः सदा रोगेण पीडितः भवति। सः स्वजनेन रहितः भवति, सः बन्धुबान्धवरहितः भवति, बन्धुविहीनः भवति इत्यर्थः। सः अतिमूर्खश्च भवति, सः अत्यन्तं मूर्खः भवति, सः अत्यन्तं क्रूरस्वभावः अज्ञश्च भवति इत्यर्थः। अत्र योगकर्तारः ग्रहाः अशुभफलमेव दत्तः सन्ति। अत्र योगस्य समीचीनत्वं न अस्ति। अस्मिन् योगे ग्रहाः शुभत्वफलं दातुम् अशक्ताः एव भवन्ति इत्यर्थः। धन्यवादः।